शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययं उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि दातारं दीप्सितान नमामि सोमेशमुमेशमादमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यापितं नमामि तं पापहरं नमामि विश्वस्य हितेररत्त नमामि रूपाणि बहूनि धत्ते यो विश्वभोक्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमाम्यजादिशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनान इक्षार्थमक्षित्रितयं यैष पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि शम्भुं पुरुषं पुराण नमामि सर्वं गमपारभाव नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि देवं परमव्ययं उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं वरदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यं मादरं वेगवरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं क्षरमक्षरं नमामि चिद्रूपममीयभावं त्रिलोचनं तं शिरसा नमामि शन्नेश्वर सम्प्रति हव्यकवं गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि विघ्नेश्वरं पुत्रप्रियं तं शिरसा नमामि देवं भवदुःखशोकविनाशनं
परमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं शिरसा नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि दातारं दीप्सितानं नमामि सोमेशमुमेशमादमामि वेदत्रयलोचनं नमामि मूर्तित्रयवर्जितं नमामि पुण्यं सदसद्व्यातितं नमामि तं पापहरं नमामि विश्वसहितेररद्द नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तः शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमाम्यजादीशपुरन्दरादिसुरासुरैरचितपदां
सोममहं नमामि नमामि शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं तं नमामि नित्यं शरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करमपि सदा नमामि नमामि दातारं दीप्सितान नमामि सोमेशमुमेशमादम् नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यापितं नमामि तं पापहरं नमामि नमामि विश्वसहितेररद्द नमामि रूपाणि बहूनि धत्ते यो विश्वभोक्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमामि नमाम्यजादिशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनान इक्षार्थमक्षित्रितयं यैष पञ्चामृतैर्गन्धसधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि नमामि शम्भुं पुरुषं पुराण नमामि सर्वं गमपारभाव नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं वरदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यमुमाधरं वेगवरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं क्षरमक्षरं नमामि चिद्रूपममीयभावं त्रिलोचनं तं शिरसा नमामि शन्नेश्वर सम्प्रति हव्यकवं ततिं गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरं गङ्गनाथपुत्रप्रियं तं शिरसा नमामि नमामि देवं
शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं शिरसा नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि दातारं दीप्सितानं नमामि सोमेशमुमेशमादमामि वेदत्रयलोचनं नमामि मूर्तित्रयवर्जितं नमामि पुण्यं सदसद्व्यादितं नमामि तं पापहरं नमामि विश्वसहितेररद्द नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमामि जातिशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनाना इक्षार्थमक्षित्रितयं यैष पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि शम्भुं पुरुषं पुराण नमामि सर्वं गमपारभाव नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं वरदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यमुमाधरं वेगवरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं क्षरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि शून्येश्वर सम्प्रति हव्यकवं ततिं गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम्
नमामि शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं शिरसा नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि दातारं दीप्सितान नमामि सोमेशमुमेशमादमामि वेदत्रयलोचनं नमामि मूर्तित्रयवर्जितं नमामि पुण्यं सदसद्व्यापितं नमामि तं पापहरं नमामि विश्वसहिते नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमाम्यजादिशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनान ईक्षार्थमक्षित्रितयं यैष पञ्चावतैर्गन्धसधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि शम्भुं पुरुषं पुराण नमामि सर्वं गमपारभाव नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं वरदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं क्षरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि शन्नेश्वर सम्प्रति हव्यकवं गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं
नमामि शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि दातारं दीप्सितानं नमामि सोमेशमुमेशमादमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यातितं नमामि तं पापहरं नमामि विश्वसहितेररद्द नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमाम्यजादिशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनानाईक्षार्थमक्षित्रितयं यैष पञ्चामृतैर्गन्धसधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि शम्भुं पुरुषं पुराण नमामि सर्वं गमपारभाव नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं वरदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं क्षरमक्षरं नमामि चिद्रूपममीयभावं त्रिलोचनं तं शिरसा नमामि शम्नेश्वर सम्प्रति हव्यकवं गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम्
नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं तं नमामि नित्यं शरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारं दीप्सितान नमामि सोमेशमुमेशमादम् नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्याधितं नमामि तं पापहरं नमामि नमामि विश्वसहितेररद्द नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमामि नमाम्यजादिशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनाना इक्षार्थमक्षित्रितयं यैष पञ्चामृतैर्गन्धसधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि नमामि शम्भुं पुरुषं पुराण नमामि सर्वं त्वमपारभाव नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि नमामि देवं परमव्ययम्
पुरुषं सोममहं नमामि नमामि शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारं दीप्सितान नमामि सोमेशमुमेशमादम् नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यापितं नमामि तं पापहरं नमामि नमामि विश्वसहितेररद्द नमामि रूपाणि बहूनि धत्ते यो विश्वभोक्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमामि नमाम्यजादिशुरासुरैरचितपादपद्मं नमामि देवी मुखवादनान इक्षार्थमक्षित्रितयं यैष पञ्चामृतैर्गन्धसधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि नमामि शम्भुं पुरुषं पुराण नमामि सर्वं गमपारभाव नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं वरदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यमुमाधरं वेगवरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं क्षरमक्षरं नमामि चिद्रूपममीयभावं त्रिलोचनं तं शिरसा नमामि शन्नेश्वर सम्प्रति हव्यकवं गतिं गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरं पुत्रप्रियं तं शिरसा नमामि नमामि
प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारं दीप्सितान नमामि सोमेशमुमेशमादं नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्याधितं नमामि तं पापहरं नमामि नमामि विश्वसहितेररद्द नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमामि नमाम्यजादिशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनाना इक्षार्थमक्षित्रितयं यैष पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि नमामि शम्भुं पुरुषं पुराण नमामि सर्वं गमपारवाम नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूप नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं वरदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीड्यमुमाधरं वेगवरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं नमामि नित्यं क्षरमक्षरं नमामि चिद्रूपममीयभावं त्रिलोचनं तं शिरसा नमामि शन्नेश्वर सम्प्रति हव्यकवं ततिं गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम्
चित्रयं येष पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि। नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करमपि सदा नमामि। नमामि दातारं दीप्सितान नमामि नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यातितं नमामि तं पापहरं नमामि। नमामि विश्वसहितेररद्द नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमामि। नमाम्यजादिशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनान इक्षार्थमक्षित्रितयं यैष पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि शम्भुं पुरुषं पुराण नमामि सर्वं गमपारभाव नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि। नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि। नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं वरदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यमुमाधरं देववरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं नमामि नित्यं क्षरमक्षरं नमामि चिद्रूपममीयभावं त्रिलोचनं तं शिरसा नमामि। शन्नेश्वर सम्प्रति हव्यकवं ततिं गतिं लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं
शम्भुं पुरुषं पुराण नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं शिरसा नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि दातारं दीप्सितानं नमामि सोमेशमुमेशमादमामि वेदत्रयलोचनं नमामि मूर्तित्रयवर्जितं नमामि पुण्यं सदसद्व्यातितं नमामि तं पापहरं नमामि विश्वसहितेररद्द नमामि रूपाणि बहूनि धत्ते यो विश्वगोप्ता सदसत्प्रणेत नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रं उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यम् उमाधरं देववरं नमामि जातीशपुरन्दरादिसुरासुरैरचितपादपद्मं नमामि देवी मुखवादनानैक्षार्थमक्षित्रितयं यैष पञ्चामृतैर्गन्धसुधूपदीपैर्विचित्रपुष्पैर्विधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि शम्भुं पुरुषं पुराण नमामि सर्वं गमपारभाव नमामि रुद्रं प्रभुमक्षयन्त नमामि शर्वं शिरसा नमामि देवं परमव्ययम् उमापतिलोकगुरुं नमामि दारिद्र्यविदारणं नमामि रोगापहरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं नमामि नित्यं शरमक्षरं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि यज्ञेश्वरं सम्प्रति हव्यकव्यं तथागति लोकसदाशिवो यः आराधितो यश्च ददाति सर्वा नमामि दानप्रियमिष्टदेवं नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि देवं वरदुःखशोकविनाशनं चन्द्रधरं नमामि गङ्गाधरमीशमीड्यम् उमाधरं देववरं नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं